ॐ प्रपूर्वगौ पूर्वजे चित्रभानु गिरावाशाम् सामि तपसा ह्यनन्तौ दिव्या सुपर्णो विरचौ विमाना अधिक्षिपन्तौ भुवनानि विश्वा हिरण्मयौ शकुनी साम्परायौ नासत्यदा सुनसौ वैजयन्तौ शुक्लं वयन्तौ तरसा सुवेमा वदिष्यन्ता विवस्वतः ग्रस्तां सुपर्णस्य बलेन वर्तिकाम् अमुञ्चतामश्विनौ सौभगाय तावत् सुवृत्तावनमन्तमायया वसत्तमागा अरुणा षष्टिश्च गावः त्रिशताश्च धेनव एकं वत्सं सुवते तं नाना नानागोष्ठा विहिता एकदोहनास्त तव दुहतो धर्ममुग्धम् एकां नाभिं सप्तशता अराहसीता प्रदिष्टन्या विंशतिरर्पिता अराः अनेमि चक्रं परिवर्तते अजरं मायाश्विनौ समनक्तिचर्षणी एकं चक्रं वर्तते द्वादशारम् क्षणाभिमेकाक्षमृतस्य धारणं यस्मिन् अधिविश्वे विषक्तास्तावश्विनौ मुञ्चतो मा विशीदतम् अमृतम् वृत्तभूयौ तिरोधत्तमाश्विनौ दासपत्नी हित्वा गिरिमश्विनौ गामुदाचरन्तौ तद्दृष्टिमन्हाप्रस्थितौ बलस्य युवां दिशो जनयथो दशाग्रे समानं मूर्तिरथयातं वियन्ति तासां यातां ऋषयोनुप्रयान्ति देवा मनुष्याः क्षितिमाचरन्ति युवां वर्णाकुरुथो विश्वरूपान्ते दीक्षिपन्ते भुवनानि विश्वा

प्रपदेन सूते सुखेन गर्भं लभेतां युवानौ गतासुरे तत्पपदेन सूते सद्यो जातो मातरमत्यगर्भः तावश्विनौ मुञ्चथो जीवसेगाः स्तोतुं न शक्नोमि गुणैर्भवन्तौ चक्षुर्विहीनः पथिसम्प्रमोहः दुर्गेऽहमस्मिन् पतितोऽस्मि कूपे युवां शरणौ शरणं प्रपद्ये धन्यवादः